एवं गुरुपदं श्रेष्ठं देवानामपि दुर्लभं हा हा हू हू गणैश्चैव गन्धर्वैरपि पूजितं ध्रुवं तेषां च सर्वेषां नास्ति तत्त्वं गुरो परं गुरोराराधनं कार्यं स्वजीवत्वं निवेदयेत् आसनं शयनं वस्त्रं वाहनं भूषणादिकं साधकेन प्रदातव्यं गुरो सन्तोषकारणं कर्मणा मनसा वाचा नित्यमाराधयेत् गुरुं दीर्घदण्डं नमस्कुर्यात् निर्लज्जो गुरुसन्निधौ शरीरमर्दं प्राणां च सद्गुरुभ्यो निवेदयेत् आत्मानपि दास्याय वैदेहो जनको यथा गुरुरेव जगत्सर्वं ब्रह्म विष्णु शिवात्मकं गुरो परतरं नास्ति तस्मात् सम्पूजयेत् गुरुं यस्यानुग्रहमात्रेण हृद्युत्पद्येत तत्क्षणात् ज्ञानं च परमानन्दः सद्गुरो शिव एव सः भस्मकीटविडन्तं हि देहं स्थूलं वरानने त्वन्मूत्ररुधिरान्त्रास्ति मलमांसादिभाजनं संसारवृक्षमारूढाः पतन्तो नरकार्णवे सर्वे येनोद्धृता लोकाः तस्मै श्रीगुरवे नमः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः देहे जीवत्वमापन्नं चैतन्यं निष्कलं परं त्वं पदं दर्शितं येन तस्मै श्रीगुरवे नमः अखण्डं परमार्धं सदैक्यं च त्वं तदोशुभम् असिना दर्शितं येन तस्मै श्रीगुरवे नमः सर्वश्रुतिशिरोरत्न नीराजितपदाम्बुजं वेदान्ताम्बुजसूर्याभ्यं श्रीगुरुं शरणं व्रजेत् चैतन्यं शाश्वतं शान्तं मायातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः स्थावरं जङ्गमं चेति यत्किञ्चित् जगत्तीतले व्याप्तं यश्च चिता सर्वं तस्मै श्रीगुरवे नमः त्वं पिता त्वं च मे माता त्वं बन्धुस्त्वं च दैवतं संसारप्रीतिभङ्गाय तुभ्यं श्रीगुरवे नमः यत्सुत्तया जगत्सत्त्वं यत्प्रकाशेन भायुतं नन्दनं च यदानन्दात् तस्मै श्रीगुरवे नमः येन चेतयता पूर्य चित्तं चेतयते नरः जाग्रत्स्वप्नसुषुप्ताद्वौ तस्मै श्रीगुरवे नमः यस्य ज्ञानादिदं विश्वम् अदृश्यं भेदभेदतः सत्स्वरूपावशेषं च तस्मै श्रीगुरवे नमः य एव कार्यरूपेण कारणेनापि भाति च कार्यकारणनिर्मुक्तः तस्मै श्रीगुरवे नमः ज्ञानशक्ति स्वरूपाय कामितार्थप्रदायिने भुक्तिमुक्तिप्रदात्रे च
तस्मै श्रीगुरवे नमः। अनेक जन्म सम्प्राप्ता कर्मकोटिविदाहिने ज्ञानानल प्रभावेन तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः न गुरोरधिकं ज्ञानं तस्मै श्रीगुरवे नमः। मन्नाद श्रीजगन्नाथो मद्गुरु श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः।